श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानां उपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। प्रथमाध्यायस्य द्वितीये पादे द्वितीयम् अधिकरणम् विधिवन्निगदाधिकरणम्। पूर्वस्मिन् अधिकरणे अर्थवादानां विधेयस्तावकत्वेन निषेधानां सविधे निन्दाजनकत्वेन प्रामाण्यं निरूपितम्। अधुना अस्मिन् द्वितीये अधिकरणे अर्थवादानां स्थावकत्वेनैव प्रामाण्यम् इति मास्तु अर्थवादवाक्यानि अपि विधायकानि भवन्ति क्वचित् इति पूर्वपक्षी आशंकते। अर्थात् पूर्वस्मिन् अधिकरणे सिद्धान्तिना यद् व्यवस्थापितमस्ति अर्थवादानां स्थावकत्वेनैव विधेयस्थावकत्वेनैव प्रामाण्यम् इति, तथा मास्तु प्रकारान्तरेणापि तस्य प्रामाण्यं सम्भवति इति आक्षिप्य समाधीयते। अतः पूर्वाधिकरणेन सह अस्य अधिकरणस्य आक्षेपिकी संगतिः वर्तते। अस्मिन् अधिकरणे त्रयः श्लोकाः वर्तन्ते। ऊर्जोऽवरुद्ध्या इत्येष विधिवन्निगदो न किं यूपोदुम्बरतां स्तौति वा तद्विधित्सया चतुर्थ्या फलतालाभात् यूपोदुम्बरता फलम् ऊर्जोऽवरोधं कथयन् कथं स्तुतिपरो भवेत् अस्तुतौदुम्बरत्वस्य अविधानात् कस्य तत्फलम् अर्थद्वैधे वाक्यभेदः तेन स्थावक एव सः इति त्रयः श्लोकाः वर्तन्ते। येषां श्लोकानां अधुना श्रूयते किल? श्रूयते। एतेषां श्लोकानाम् अर्थवर्णनम् अन्ते क्रियते। प्रथमा पंक्तिः इदम् आम्नायते औदुम्बरो यूपो भवति ऊर्ध्वा उदुम्बरः ऊर्पशवः ऊर्जैवास्मा ऊर्जं पशूनाः प्नोति ऊर्जोऽवरुध्यै इति एतानि वाक्यानि वर्तन्ते। अत्र अमृत शब्दाभिधेयः अत्यंत सारभूतः सूक्ष्मः अन्नरसः ऊर्क् उच्यते। ऊर्क् शब्दस्य कः अर्थः इति निरूपयति ग्रन्थकारः। अस्माभिः भोज्यं किमपि गृह्यते चेत् सेव्यते चेत् तस्य पाकानन्तरम् इत्युक्ते भोजनं क्रियते, औष्ण्यवशात् पाकः भवति किल अन्तः, परिपक्वतां यदा याति तदनन्तरं भुक्तस्य परिणामरूपेण बलरूपेण यः भवति सा ऊर्क् इत्युच्यते। बलम् इति वा भवतु, बलः इत्युच्यते किल। तमिळ् भाषायां सत् इत्युच्यते, तदेव ऊर्क् शब्देन अभिधीयते। पश्यन्तु, अमृत शब्दाभिधेयः अत्यंत सारभूतः सूक्ष्मः अन्नरसः स एव ऊर्क् इत्युच्यते।
अनन्तरम् उदुम्बररूप ऊर्जा यजमानार्थम् अध्वर्युः पशुरूपाम् ऊर्जम् आप्नोति। अत्र वाक्यस्य अर्थवर्णनं क्रियते। उदुम्बररूपया ऊर्जा इत्युक्ते औदुम्बरो यूपो भवति ऊर्ध्वा उदुम्बरः इत्यत्र उदुम्बरः ऊर्ध्वरूपः वर्तते इति अनेन वाक्येन प्रतिपाद्यते किल। तस्मात् उदुम्बरः अपि ऊर्ध् श्रेष्ठः पदार्थः बलरूपः साररूपः इत्यर्थः। एवमेव अग्रे ऊर् पशवः इत्यपि वर्तते। तर्हि पशुः अपि ऊर्क् अस्ति। अनेन किम् अवगम्यते इति कथयति पूर्वपक्षी। उदुम्बररूप ऊर्जा उदुम्बरः इति कश्चन काष्ठविशेषः तदधुना ऊर्क् इति उक्तं। तस्मात् तादृश ऊर्जा उदुम्बरेण यूपं कृत्वा पशुरूप ऊर्क् प्राप्नोति। कः प्राप्नोति? अध्वर्युः प्राप्नोति। कस्मै? यजमानाय इति अर्थः। तदेव अत्र उच्यते उदुम्बररूप ऊर्जा यजमानार्थं न तु स्वार्थं। यजमानार्थम् अध्वर्युः पशुरूपाम् ऊर्जम् आप्नोति। ततः यूपस्य औदुम्बरत्वम् ऊर्क् ऊर्ज संपादनाय भवति इत्यर्थः। औदुम्बरेण किमर्थं यूपः कर्तव्यः इत्युक्ते पशुरूप ऊर्क् संपादनाय इत्यर्थः अधुना पूर्वपक्षिणा उच्यते। अत्र पशुरूप फलबोधकं पदं किमपि अस्ति वा इति चेत् ऊर्जोवरुध्यै इत्यत्र अवरुध्यै इति चतुर्थ्यन्तं पदं वर्तते। कुतः अयं प्रश्नः इत्युक्ते ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यत्र कमिपदयोगात् स्वर्गस्य उद्देश्यत्वम् अवगम्यते, स्पष्टम् अवगम्यते। तद्वत् अत्र पशुकामः इत्यादि पदानि न वर्तन्ते उद्देश्यं बोधयितुम्। अथापि पशुरूप फलम् अत्र भवति इति कथं ज्ञायते इति चेत् ऊर्पशवः इत्यत्र ऊर्क् स्वरूपा वर्तते पशुः इति यस्मादुक्तम्। अग्रे च ऊर्जोवरुध्यै इत्यत्र अवरुध्यै इति वर्तते किल चतुर्थ्यन्तं पदं। तेन इदम् अवगम्यते अत्र पशुरूप फलोद्देशेनैव उदुम्बरत्वं विधीयते इति पूर्वपक्षी कथयति। तदेव अत्र निरूपयति। पश्यन्तु अत्र अवरुध्यै इति तादर्थ्ये चतुर्थी तदर्थं पशुरूप फल प्राप्त्यर्थम् इत्यर्थः। तया फलत्वं गम्यते। चतुर्थ्या तया फलत्वं गम्यते। तत्र दृष्टान्तं प्रदर्शयति। धनलाभाय राजसेवा इति लोके बहुत्र दृष्टं वर्तते व्यवहारः। तर्हि राजसेवा किमर्थं कर्तव्या इति चेत् धनलाभाय इत्यत्र चतुर्थी श्रूयते। तद्वदेव अत्रापि धनलाभाय राजसेवा इत्यादौ तद्दर्शनात् चतुर्थ्याः तदर्थत्व अवबोधनं तत्र दृश्यते इत्यर्थः। धनलाभाय राजसेवा इत्यादौ तद्दर्शनात् न च फलपरस्य वचनस्य स्थावकत्वं युज्यते। सिद्धान्ती कथयिष्यति अर्थवादवाक्यमत्र स्तुतिबोधकमेव न फलसम्बन्धबोधकमस्ति इति कथयिष्यति। तन्मनसि निधाय पूर्वपक्षी वदति फलपरस्य वचनस्य स्थावकत्वं न युज्यते। कुतः? फलं बोधयितुम् आगतमिदं वाक्यम्। एकस्यैव वाक्यस्य कार्यद्वयं न सम्भवति इति पूर्वपक्षिणः अभिप्रायः। यदि
फलपरस्यापि वचनस्य वाक्यस्य स्थावकत्वम् अङ्गीक्रियते तर्हि ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यत्र स्वर्गकामशब्दस्यापि फलसम्बन्धबोधकत्वं न स्यात् किन्तु स्थावकत्वमेव स्यात्। इदं तु भवतामपि नेष्टं वर्तते सिद्धान्तिनां। तदेव वदति पूर्वपक्षी। पश्यतु, अन्यथा अर्थात् फलपरस्य वाक्यस्य वचनस्य स्थावकत्वे स्थावकत्व स्वीकारे स्वर्गकामः इत्यत्र स्वर्गशब्दस्यापि ज्योतिष्टोम स्थावकत्व प्रसंगात् प्रसंग आपत्तिः स्यात् इति प्राप्ते ब्रूमः सिद्धान्तः। अयम् ऊर्क अवरोधः, अवरोधो नाम प्राप्तिः इत्यर्थः। ऊर्क अवरोधः फलमिति भवता पूर्वपक्षिणा उच्यते। कस्य फलम्? उदुम्बरत्वस्य वा अथवा कस्य वर्तते इति पृच्छति। कस्य फलं स्यात्? किम् अविहितस्य औदुम्बरत्वस्य उत विहितस्य? उदुम्बरकाष्ठस्यैव एतादृशं फलं स्वर्गरूप फलम् उच्यते चेत् यथा दध्ना जुहुयात् इन्द्रियकामस्य इति वर्तते किल। दध्ना जुहोति अथवा दध्ना इन्द्रियकामस्य जुहुयात् इति उदाहरणं स्वीकुर्मः चेत् सम्यक् भवति। दध्ना इन्द्रियकामस्य जुहुयात् इत्यत्र इन्द्रियरूपफलोद्देशेन दधिरूपद्रव्यं विधीयते इति सिद्धान्तः वर्तते। तद्वत् अत्रापि उदुम्बरत्वं विधीयते पशुरूपफलोद्देशेन इति वा इति पृच्छति। तथा च सिद्धान्तिनः प्रश्नः कः? विहितस्य उदुम्बरत्वस्य एतादृशं फलं भवति वा अविहितस्य वा इति प्रश्नः। पश्यन्तु, किम् अविहितस्य औदुम्बरत्वस्य उत विहितस्य? न आद्यः इत्युक्ते अविहितस्य उदुम्बरत्वस्य फलसाधनत्वम् अस्तु इति भवता वक्तुं न शक्यते। तथा नैव सम्भवति। यदि अविहितस्यापि उदुम्बरत्वस्य फलसाधनत्वं स्यात् तर्हि वने स्थितस्य उदुम्बरत्वस्यापि फलसाधनत्वं सिद्ध्येत। तथा न अङ्गीक्रियते। पश्यन्तु, दध्ना इन्द्रियकामस्य जुहुयात् इत्यत्र दधि इन्द्रियरूपफलसाधनम् इति अवगम्यते। किं दधि गृहस्थं दधि वा अथवा कर्मणि सम्बद्धं यद् द्रव्यं तद्द्रव्यं वा? किं द्रव्यं तत्र फलसाधनं भवति? कर्मणि यत् कर्मसम्बद्धद्रव्यस्यैव किल, न तु गृहे स्थितस्य। तद्वत् अत्रापि उदुम्बरत्वस्य विहितस्यैव फलसाधनत्वं भवति, न तु अविहितस्य। तदेव अत्र उच्यते न आद्यः इत्युक्ते अविहितस्य फलसाधनत्वं न भवति इत्यर्थः। कुतः? अनुष्ठानमन्तरेण द्रव्यमात्रात् फल अनुत्पत्तेः फलं न जायते। तर्हि विहितस्यैव इति निर्णयः कृतः इति चिन्तयन्तु। द्वितीये विहितस्यैव उदुम्बरत्वस्य फलसाधनत्वं चेत् द्वितीये किमत्र विधिः प्रत्यक्षः? एतेषु वाक्येषु कुत्रापि विधिः श्रूयते वा? न श्रूयते। कदाचित् अस्माकं संशयः स्यात्, औदुम्बरो यूपो भवति इत्यत्र भवति इति शब्देन विधिः उच्यते इत्यस्तु इति अस्माकं संशयः स्यात्। तथा नास्ति इति सिद्धान्तेन उच्यते। पश्यन्तु, न आद्यः द्वितीये किमत्र विधिः प्रत्यक्षः नास्ति। कुतः? भवति इति लट् निर्देशः वर्तते इति कृत्वा। तर्हि एतादृश स्तुतिं दृष्ट्वा अस्माभिः विधिः उन्नेयः भवति। अर्थवादवशात् विधिः अस्माभिः कल्पनीयः। औदुम्बरेण यूपं कुर्यात् इत्येतादृशं किञ्चित् वाक्यं कल्पनीयं, विधिवाक्यं कल्पनीयम्। एतत् सर्वं कल्पनीयम् इत्युक्ते अनुमातव्यम् इत्यर्थः। भवतु, तदर्थं किम् अपेक्षितं?
एतेषु वाक्येषु औदुम्बरो युपो भवति इत्यारभ्य ऊर्जोवरुद्ध्यै पर्यन्तं विद्यमान वाक्य समूहस्य स्तुतौ तात्पर्यम् अस्माभिः वक्तव्यम्। यदि स्तुतिपरत्वम् अङ्गीक्रियते तर्हि एव एतादृश अर्थवादवशात् अस्माभिः विधिः कल्पयितुं शक्यते। अहं लौकिकम् एकं दृष्टान्तं वदामि। अधुना कश्चन उत्सवः अत्र प्रचलति। अहं ध्वनियन्त्रणं किञ्चित् मैक् स्वीकृत्य भाषणं करोमि, सर्वेषां पुरतः भाषणं करोमि। अस्माकं प्रधानमन्त्रिणः स्तुतिं करोमि किमपि। तेन किम् अवगम्यते सर्वेषां, पश्यन्तु किमर्थं सः प्रधानमन्त्रिणः विषये किमपि वदति। अत्र तु उत्सवः प्रचलति, कः अतिथिः इति न ज्ञायते, अनेन तु प्रधानमन्त्रिणः स्तुतिः क्रियते। तेन किम् अवगम्यते, कदाचित् प्रधानमन्त्री अत्र मुख्यातिथिर्वा इति भवति किल अस्माकं प्रत्ययः। अधुना भवद्भिः अनुमीयते किल तत्र किं कारणं, प्रधानमन्त्री अत्र अतिथिः भविष्यति इत्यत्र किं कारणं, तस्य स्तुतेः श्रवणात् इति अस्माभिः किञ्चित् ऊह्यते। तद्वदेव अत्रापि यदि औदुम्बरो यूपो भवति इत्यादिषु वाक्येषु उदुम्बरत्वस्य स्तुतिः क्रियेत तर्हि तस्य विधानम् आवश्यकम् इति अस्माभिः चिन्त्यते। परन्तु विधिवाक्यं किमपि नास्ति चेत् अस्माभिः कल्प्येत, एवमेव कल्प्येत। किमिति, औदुम्बर काष्ठेन यूपं भावयेत् इत्यादिकं किमपि। तर्हि अत्र विधिः प्रत्यक्षः नास्ति, उन्नेयः। तदपि कथम् इत्युक्ते स्तुतिं दृष्ट्वा। पूर्वपक्षिणा तु अत्र स्तुतिः नैव अङ्गीक्रियते, तर्हि कथं विधिर्भवति। प्रश्नः अवगतः वा अधुना? कल्पनीयः एव। कल्पनीयः एव, तत्र संशयो नास्ति। कल्पनीयः चेत् किम् अपेक्षितम्, एतेषु वाक्येषु स्तुतिः उच्यते इति अङ्गीकर्तव्यम्। पूर्वपक्षिणा तु तद् न अङ्गीक्रियते। एतानि वाक्यानि प्राशस्त्यपराणि न इति किल तेन उक्तम्। अधुना कः क्लेशः अस्ति इति अवगतं वा? अवगतम्। तदेव अत्र उच्यते। द्वितीये किमत्र विधिः प्रत्यक्षः नास्ति, उन्नेयः। उत उन्नेयः इति वर्तते। प्रत्यक्षं चेत् अनुमानस्य तत्र आवश्यकता नास्ति। प्रश्नः क्रियते, प्रत्यक्षः वा उत उन्नेयः वा इति। न आद्यः, प्रत्यक्षः नास्ति। कुतः नास्ति? औदुम्बरो यूपो भवति इत्यत्र यद्यपि विद्यते इतीव भाति तथापि नास्ति। कुतः नास्ति इति वदति। औदुम्बरो यूपो भवति इत्यत्र लिङ् प्रत्यय अश्रवणात् भवतु। उन्नेयः भवति विधिः चेत् द्वितीये उन्नेयत्वे, विधेः उन्नेयत्वे स्तुत्या सह उन्नेयः, न च अत्र स्तुतिम् अङ्गीकरोषि त्वं पूर्वपक्षी। तर्हि कथं भवतां मते विधिः उन्नेयः भवति? नैव भवति इत्यर्थः। अथ उच्येत, पक्षान्तरम् उच्यते। यदि पूर्वपक्षी त्वम् एवं वदेः, पक्षान्तरं किमिति, विधानाय औदुम्बरत्वं स्तूयते तत् फलं च अवबोध्यते इति। पश्यन्तु, एतैः वाक्यैः औदुम्बरत्वस्य स्तुतिः क्रियते। एवं तदपि किमर्थम्, औदुम्बरत्वस्य विधानं भवतु इति धिया स्तुतिः क्रियते। तथा च विधिवाक्यैः औदुम्बरत्वं स्तूयते तत् फलं च बोध्यते इति उभयमपि कार्यम्। किं किं पश्यन्तु, स्तुतिः अपि अङ्गीक्रियते। किमर्थं स्तुतिः अङ्गीक्रियते? विधेः उन्नयनार्थम् औदुम्बरत्वस्य स्तुतिः। एवमेव एतानि वाक्यानि फलसम्बन्धमपि बोधयन्ति इत्यस्तु इति कः कथयति?
सिद्धान्ति कथयति किं सिद्धान्ति कथयति न पूर्वपक्षी एवं कथयति। यदि पूर्वपक्षी त्वम् एवं वदसि तर्हि तत् न समीचीनम् इति कथयति। पश्यन्तु, अथ उच्येत, त्वया एवम् उच्येत, किमिति? विधानाय औदुम्बरत्वं स्तूयते, तत्फलं च अवबोध्यते इति। तर्हि किं भवति? अर्थवादवाक्यानां कार्यद्वयं भवति। पश्यन्तु, तर्हि वाक्यं भिद्येत। सर्वेषां वाक्यानां स्थावकत्वं चेत् तदानीम् एकवाक्यता सिद्ध्यति। यदि कानिचन वाक्यानि स्थावकानि, कानिचन वाक्यानि फलसम्बन्धबोधकानि, तर्हि वाक्यभेदः। तदेव अत्र सिद्धान्तेन उच्यते। तर्हि वाक्यं भिद्येत, ततः फलविधिवत् निगद्यमानम् अपि एतद्वाक्यं स्थावकमेव। पश्यन्तु कथं वाक्यभेदः इत्युक्ते, आदौ सिद्धान्ते कथमस्ति प्रकारः इति वदामि। सिद्धान्ते कथं प्रकारः अस्ति? एतानि वाक्यानि स्थावकानि वर्तन्ते, तानि दृष्ट्वा विधिः अस्माभिः कल्प्यते। औदुम्बरो यूपो भवेत् इति वा, औदुम्बरेण यूपं कुर्यात् इति वा, किमपि अस्माभिः विधिवाक्यं किञ्चित् कल्प्यते। तेन किं विधीयेत? कल्पितवाक्येन, कल्पितविधौ कस्य विधानं क्रियते इति मम प्रश्नस्य अभिप्रायः। औदुम्बरयूपत्वं औदुम्बरत्वं विधीयते इति। यूपत्वं विधीयते इति न, तत् उद्देश्यं वर्तते, तत् प्राप्नोति एव अधिदेशादेव। केवलम् उदुम्बरत्वं विधीयते। तर्हि विधेयः, विधेयं भवति उदुम्बरत्वं। तस्य स्तुतिः एतैः अर्थवादवाक्यैः क्रियते। तर्हि कल्पितवाक्यस्य एतेषां च एकवाक्यता अस्ति। यथा वायव्यं श्वेतमालभेत इति विधिवाक्यं, तदनन्तरं वायुर्वीक्षेपिष्टा देवता इत्यादीनां च एकवाक्यता यथा अस्ति, तथैव अधुना कथं जातमिति पश्यन्तु। सिद्धान्ते औदुम्बरेण यूपं कुर्यात् इति कल्पितं किञ्चित् विधिवाक्यं, तेन उदुम्बरत्वं विधीयते। विधीयमानस्य उदुम्बरत्वस्य एतेषु वाक्येषु स्तवः क्रियते, स्तुतिः क्रियते। तर्हि एकवाक्यता अस्ति न वा? अस्ति अस्ति। पूर्वपक्षे चिन्तयन्तु। पूर्वपक्षी किं कथयति? अत्र स्तुतिरेव नास्ति इति कथयति। आदौ एवमेव सः अकथयत्, स्तुतिरेव नास्ति इति। स्तुतिर्नास्ति चेत् औदुम्बरत्वस्य विधानमेव न सम्भवति। स्तुतिः अस्ति चेदेव विधेः उन्नयनं सम्भवति। तदेव नास्ति इति आदौ अकथयत्, अनन्तरं स्वमतं परिवर्तितवान्। इत्युक्ते अत्र स्तुतिः अपि क्रियते, फलसम्बन्धोऽपि विधीयते इति अवोचत्। तदानीं पश्यन्तु, द्वितीयं पक्षम् आश्रित्य, पूर्वपक्षिणा उक्त पक्षम् आश्रित्य यदि आलोचयामः, तर्हि वाक्यभेदः कथम् इत्युक्ते, अत्र स्तुतिः क्रियते। औदुम्बरो यूपो भवति इत्यादि वाक्यैः स्तुतिः क्रियते। एवमेव ऊर्जोऽवरुद्ध्यै इति वाक्येन फलसम्बन्धः बोध्यते। तर्हि एतेषां सर्वेषाम् एकवाक्यता अस्ति न वा? एकवाक्यता नाम समानार्थबोधकत्वम् अस्ति वा? नास्ति। कुतः नास्ति? एकं वाक्यं स्तुतिं करोति, अन्यद् वाक्यं फलसम्बन्धं बोधयति चेत् एकवाक्यता नास्ति एव अत्र। तर्हि वाक्यभेदः भवति। वाक्यभेदः कथमिति स्पष्टम् अवगतं वा? अवगतम्। अत एव अयं पक्षः त्याज्यः। ततः फल, यद्यपि अत्र फलविधिवत् दृश्यते वाक्यानि, परन्तु फलविधायकानि न वर्तन्ते। एवं दृष्ट्वा ऊर्जोऽवरुद्ध्यै इति चतुर्थ्यन्तं पदमस्ति, ऊर्क् शब्दः अस्ति। एतत् सर्वं दृष्ट्वा एतानि अर्थवादवाक्यानि फलसम्बन्धबोधकानि इति भासेत, अथापि न।
पूर्वस्मिन् अधिकरणे यथा उक्तम् अर्थवादवाक्यानां स्थावकत्वेन प्रमाणम् इति प्रामाण्यमिति तथैव अत्रापि इति उच्यते। ततः इत्युक्ते एवं रूपेण वाक्यभेदभयात् एकवाक्यतायाः नाशः भवेत् इति कृत्वा फलविधिवत् निगद्यमानमपि एवं दृश्यमानमपि वाक्यम् इदम् एतद्वाक्यं स्थावकमेव इति उच्यते। अधुना उक्तस्य समग्रस्य विषयस्य संग्रहः क्रियते। ऊर्जोऽवरुद्ध्या इत्येषः विधिवत् निगदः न किम् इत्युक्ते ऊर्जोऽवरुद्धि इत्येषः विधिवन्निगदः विधिवद् अस्ति न वा इत्युक्ते विधिः अथवा न किम् केवलं यूप औदुम्बरतां स्तौति सिद्धान्तः अयं। सिद्धान्तः इत्युक्ते संशयः आदौ प्रदर्शनीयः किल। अत्र एकेन श्लोकेन संशयप्रदर्शनं क्रियते। कथं पश्यन्तु, ऊर्जोऽवरुद्धि इत्येषः विधिवत् निगदः इति प्रथमः पक्षः। न किम् इत्युक्ते यूप औदुम्बरतां स्तौति द्वितीयः पक्षः, केवल स्तुतिमात्रम् इति। तृतीयः पक्षः स्तौति। किमर्थं स्तौति? तद्विधित्सया औदुम्बर विधानार्थं स्तुतिं करोति। तृतीयः पक्षः इत्युक्ते स्तौति फलसम्बन्धमपि बोधयति इति वा इति त्रयः पक्षाः अत्र प्रदर्शिताः। तत्र प्रथमः पक्षः, तृतीयः पक्षः, पूर्वपक्षः। पूर्वपक्षस्य उल्लेखनं श्लोके क्रियते। चतुर्थ्या फलता लाभात् यथा द्वितीयया विभक्त्या उद्देश्यत्वम् ईप्सितत्वाख्यम् उद्देश्यत्वम् अवगम्यते, तद्वदेव चतुर्थ्या विभक्त्या अपि। चतुर्थ्या फलता लाभात् यूप औदुम्बरता फलम् ऊर्जोऽवरोधं कथयन् यूप औदुम्बरतायाः फलं किम्? ऊर्जः अवरोधः। अवरोधो नाम अत्र प्राप्तिः। कथयन् कथं स्तुतिपरः भवेत्? एतावत्पर्यन्तं पूर्वपक्षः। स्तुतिपरः न भवति, फलसम्बन्धबोधकः इत्यर्थः। अस्तुत औदुम्बरत्वस्य अविधानात् अस्तुतौ उदुम्बरत्वस्य इति विभागः कर्तव्यः। अविधानात् उदुम्बरत्वम् एतावता न विहितम्। एवं रूपेण अविहितस्य औदुम्बरत्वस्य स्तुतिः न संभवति। कस्य फलं भवेत्? विहितस्य फलं कदाचित् भवेत्। उदुम्बरत्वं विहितं चेत् तस्य फलं भवेत्, पशुरूपं फलं। तदेव न विहितम् इत्यर्थः। अर्थद्वैधे अन्ते यः पक्षः उक्तः अथ उच्येत इति तदत्र संगृह्यते। पश्यन्तु, अथ उच्येत इत्यत्र किम् उक्तम्? औदुम्बरस्य विधानार्थं स्तुतिरपि क्रियते, फलसम्बन्धः अपि बोध्यते इत्युक्तं। तदेव अत्र उच्यते। अर्थद्वैधे वाक्यभेदः स्यात्, तेन वाक्यभेदभयात् स्थावकः एव सः इति समग्रस्यापि अधिकरणस्य संग्रहः कृतः। अत्रैव प्राभाकरमतानुसारेण अधिकरणरचना क्रियते। अत्रैव गुरुमतेन पूर्वोत्तरपक्षौ आह। आप्नोति इति विधित्वस्य वादत्वस्याप्यनिर्णयात् न प्रमाचोदनेत्येतन्नवादो ह्येकवाक्यता। ऊर्जं पशूनाप्नोति इति अपूर्वार्थत्वात् विधित्वं प्रतिभासते, लिंगाद्यभावात् अर्थवादत्वं च प्रतिपाद्यते इत्यर्थः। पश्यन्तु, औदुम्बरो यूपो भवति इत्यत्र ऊर्जं पशूनाप्नोति इत्यनेन पशुरूपफलोद्देशेन विधीयते इति अवगम्यते। कुतः? पशुरूपफलस्य फलसम्बन्धस्य अज्ञातत्वात्। तर्हि अज्ञातत्वेन अपूर्वार्थत्वम् अवगम्यते। अतः विधित्वं भवतु इति एकया दृष्ट्या ज्ञायते।
परन्तु औदुम्बरो युपो भवति इति लिङ्गाद्यभावात् अस्य विधित्वं वक्तुं न शक्यते इत्यपि ज्ञायते। तर्हि अर्थवादत्वमस्तु इति कदाचित् भवेत् अस्माकं बुद्धौ। तर्हि एवं रूपेण प्रकारद्वयेन वर्तमानत्वात् अस्य वाक्यस्य अप्रामाण्यमेव इति कथयति सः। पश्यन्तु, ऊर्जं पशूनाप्नोति इति अपूर्वार्थत्वात् विधित्वं प्रतिभासते, लिङ्गाद्यभावात् अर्थवादत्वं प्रतिपाद्यते, अतः संदिग्धत्वात् न प्रामाण्यं चोदनायाः, न केवलम् अस्य वाक्यस्य समग्र चोदनायाः अप्रामाण्यमस्तु इति प्राभाकरमतानुसारेण पूर्वपक्षः। पङ्क्त्यर्थः सम्यक् अवगतः वा? अवगतम्। सिद्धान्तः उच्यते एकवाक्यत्वलाभेन अर्थवादत्वं निर्णीयते। यथा भाट्टमते एकवाक्यता अंगीकृता तद्वदेव अत्रापि एकवाक्यत्वलाभेन अर्थवादत्वं निर्णीयते, अतः प्रमाणं चोदना इति राद्धान्तः सिद्धान्तः इत्यर्थः। अग्रिमं तृतीयम् अधिकरणं हेतुवन्निगदाधिकरणम्। पूर्वं तु फलसम्बन्धबोधकत्वेन अर्थवादवाक्यानां प्रामाण्यम् अस्तु इति पूर्वपक्षिणा पृष्टम्। पश्यन्तु, क्रमेण एवमस्ति। प्रथमाधिकरणे सिद्धान्तिना किं निरूपितम्? अर्थवादवाक्यानां विधेयस्तावकत्वेन प्रामाण्यमस्ति इति स्थापितम्। द्वितीयाधिकरणे पूर्वपक्षिणा किम् आशङ्कितम्? केवलस्तावकत्वेनैव अर्थवादानां प्रामाण्यं मास्तु, फलसम्बन्धबोधकत्वेनापि अस्तु इति आशङ्कितम्। अधुना स एव पूर्वपक्षी किं पृच्छति? यद्यपि फलसम्बन्धबोधकत्वेन प्रामाण्यं न संभवति, अन्यस्मिन् उदाहरणे हेतुसमर्पकत्वेन अर्थवादवाक्यानां प्रामाण्यमस्तु। तर्हि त्रिषु अपि अधिकरणेषु प्रामाण्यमस्ति इति संशयो नास्ति। केन रूपेण इत्यत्र संशयः। प्रथमाधिकरणे सिद्धान्तिना व्यवस्था कृता प्रामाण्यं वर्तते इति, तद् अंगीकृतं पूर्वपक्षिणापि। द्वितीयाधिकरणे भवता येन प्रकारेण प्रामाण्यं सम्पादितं तथा मास्तु इत्येव अभिप्रायः पूर्वपक्षिणः। तृतीयाधिकरणेऽपि प्रामाण्यम् अंगीकृत्यैव प्रकारान्तरेण प्रामाण्यम् अस्तु इति पृच्छति। अतः अत्रापि आक्षेपिकी संगतिः एव वर्तते इति ज्ञातव्यम्। तर्हि पूर्वाधिकरणापेक्षया अत्र किं वैलक्षण्यं वर्तते? उभयोः विषयः समानः। कः भेदः अस्ति? ईषद् भेदः अस्ति। तत्र फलसम्बन्धबोधकत्वेन अर्थवादवाक्यानां प्रामाण्यं कथ्यते पूर्वपक्षिणा, अत्र तु हेतुसमर्पकत्वेन। एतावानेव किल भेदः इति चेत् तथा न। पश्यन्तु, तत्र पूर्वस्मिन् अधिकरणे फलबोधकशब्दः नासीत्, द्वितीयादिकं नासीत्। विद्यमानायाः चतुर्थ्याः तादृश अर्थवर्णनं तेन कृतम्। साक्षात् स्वर्गकामः इति शब्देन यथा स्वर्गस्य फलता बोध्यते तद्वत्, अथवा द्वितीया वा क्वचित् अस्ति, तद्वत् अत्र नास्ति। पूर्वस्मिन् अधिकरणे औदुम्बरो युपो भवति इत्यादिषु क्वापि उद्देश्यबोधकः शब्दः साक्षात् नासीत्। अधुना अस्मिन् अधिकरणे यत् उदाहरणं प्रदर्श्यते तत्र हि इति कश्चन शब्दः हेतुबोधकः साक्षात् वर्तते इति भेदः, स्थलभेदः वर्तते। स्पष्टम् अवगतं वा इदम्? इतः परम् अधिकरणं पश्यामः, तदानीम् इतोपि स्पष्टता भवेत्। आदौ श्लोकद्वयमस्ति, तत् पठामि। तेन ह्यन्नमिति प्रोक्तः वादो हेतुरुतस्तुतिः हिना श्रुता हेतुतातः शूर्पमन्यच्च साधनं शूर्पसाधनता श्रौती नाश्रौतैः सा विकल्प्यते अतो निरर्थको हेतुः स्तुतिस्तस्मात् प्रवर्तिका।
शूर्पेण जुहोति तेन ह्यन्नं क्रियते इति चातुर्मास्ये वर्तते। तत्र कस्मिंश्चित् कर्मणि किं क्रियते, शूर्पे पात्राणि, लघु लघु पात्राणि, पिष्टनिर्मितानि पात्राणि संस्थाप्य पत्नी आनयति, अनन्तरं तत् अग्नौ प्रक्षिप्यते इति तत्र प्रक्रिया वर्तते। तत्र शूर्पेणैव तेषाम् आनयनं, शूर्पे संस्थाप्य आनयनं क्रियते। शूर्पेण जुहोति इत्यपि वर्तते, तत् एवं प्रक्षिपन्ति अग्नौ। तर्हि शूर्पे संस्थापितानां द्रव्याणां प्रक्षेपः। अत्र इदं वाक्यं वर्तते शूर्पेण जुहोति इति वाक्यं भवतु। अनेन किम् अवगम्यते, शूर्पस्य होम साधनत्वम् अवगम्यते। शूर्पेण इत्यत्र तृतीया वर्तते इत्यतः साधनत्वं स्पष्टं वर्तते। तदनन्तरम् एकं वाक्यं तेन हि अन्नं क्रियते इति। तेन शूर्पेण हि यस्मात् अन्नं क्रियते। अधुना हि शब्देन हेतुत्वम् उक्तं। किमिति? अन्न हेतुत्वम् उक्तम्। अस्तु, तेन किम् इत्युक्ते, यदि अत्र स्तुतिः इति सिद्धान्तरीत्या अङ्गीक्रियते तर्हि क्लेशो नास्ति। परन्तु पूर्वपक्षिणा किं क्रियते, शूर्पस्य होमसाधनत्वं कुतः इति चेत् अन्नसाधनत्वात्। तद् कथम् अवगम्यते? हि शब्देन अवगम्यते। हि यस्मात् इदं शूर्पम् अन्नसाधनं तस्मात् तत् होमसाधनं भवति, तेन क्रियते इति तेन पूर्वपक्षिणा उच्यते। पश्यन्तु, तेन ह्यन्नं क्रियते इति अयम् अर्थवादः विधेये शूर्पे हेतुत्वेन अन्वेति, न तु स्थावकत्वेन। इति कः कथयति? पूर्वपक्षी कथयति। स्थावकत्वेन न अन्वेति, हेतुत्वेन। हेतुसमर्पकः अयम् अर्थवादः वर्तते इति। तत् कथम् अवगतं? हि शब्दस्य हेतुवाचित्वात्। इदमेव मया पूर्वमुक्तं। पूर्वस्मिन् अधिकरणे उद्देश्यबोधकः शब्दः साक्षात् नासीत्, अस्मिन् अधिकरणे तु तथा नास्ति। तादृशम् उदाहरणं गृहीतं यत्र साक्षात् शब्दः एव वर्तते। इत्युक्ते अर्थवादानां स्थावकत्व अतिरिक्तरीत्यापि प्रामाण्यं बोधयितुं प्रकारान्तरं वक्तुं कश्चन शब्दः वर्तते इति अभिप्रायः। हि शब्दस्य हेतुवाचित्वात् यस्मात् अन्नसाधनं तस्मात् शूर्पेण होतव्यम् भवतु। अयमेव अर्थः भवतु। तेन कः क्लेशः इति प्रश्नः भवति किल? अस्ति। यदि एवं हेतुत्वम् अङ्गीक्रियते तर्हि किं भवति? यद्यद् अन्नसाधनं भवति तत्सर्वं होतव्यं भवेत्, होमसाधनं भवेत्। कुतः? अत्र शूर्पस्य होमसाधनत्वं केन हेतुना व्यवस्थापितं पूर्वपक्षिणा इत्युक्ते अन्नसाधनत्वेन हेतुना। तर्हि व्याप्तिः गृह्येत। किमिति? यद्यत् अन्नसाधनं तत्सर्वं होमसाधनं होतव्यम् इति वा? तर्हि दर्वीपिठरादीनां पात्राणामपि होमसाधनत्वम् अस्ति इति कृत्वा अत्र अग्नौ प्रक्षेपः तस्य आवश्यकः भवेत्। होमसाधनत्वं तस्य सिद्ध्येत्, अन्नसाधनत्वम् अस्ति इति कृत्वा। अयमेव क्लेशः। पश्यन्तु, तस्मात् शूर्पेण होतव्यम् इत्युक्ते यद्यद् अन्नसाधनं दर्वीपिठरादिकं तेन सर्वेण होतव्यम् इति लभ्यते। ततः पिठरादयः तावन्मात्रं क्लेशः इति न। अन्नसाधनत्वं हेतुः इत्युक्तः किल? तेन किं भवति? दर्वीपिठरादीनामपि हेतु होमसाधनत्वम् अस्ति। कुतः? अन्नसाधनत्वात्। तेन किं भवति? शूर्पेण सह विकल्पः। यथा दध्ना जुहोति पयसा जुहोति इत्यत्र समान बलवत्वात् तेषां द्रव्याणां परस्परं विकल्पः इत्युक्तं तद्वत् स्यात् इति पूर्वपक्षिणः अभिप्रायः। ततः पिठरादयः शूर्पेण सह विकल्प्यन्ते इति प्राप्ते सिद्धान्तः उच्यते शूर्पस्य होमसाधनत्वं श्रौतं, श्रुत्या उक्तं।
शूर्पेण जुहोति इत्यत्र तृतीया श्रुतिः वर्तते। तेन शूर्पस्य होमसाधनत्वं कथम् अवगतम् इत्युक्ते श्रुत्या अवगतं वर्तते। भवतां मते दर्वीपिठरादीनां होमसाधनत्वं केन प्रमाणेन अवगतं? न श्रुत्या किन्तु अनुमानेन। होमसाधन अन्नसाधनत्वरूप हेतुना तत् साधितं भवता। तथा च प्रमाणानाम् इत्युक्ते श्रुतिरूप प्रमाणस्य अनुमानस्य च समबलत्वं नास्ति। अयं विषयः सम्यक् अवगतः वा? अवगतः। तदेव अत्र उच्यते शूर्पस्य होमसाधन। प्रश्नः कः? शूर्पस्य होमसाधनत्वं श्रौतम् कथं तृतीयया तदवगमात् पिठरादीनां तु आनुमानिकम् अनुमानप्रमाणगम्यम् इत्यर्थः। अतः असमानबलत्वात् न विकल्पः युक्तः। ततः हेतुः व्यर्थः। तर्हि अत्र अनेन अर्थवादेन समर्पकं क्रियते इत्यत्र किं प्रयोजनमस्ति? किमपि नास्ति। ततः हेतुः व्यर्थः। किञ्च अत्र क्रियते इति वर्तते, वर्तमानकालनिर्देशः भवति। वर्तमानकालनिर्देशेन हेतुत्वसमर्पणं न सम्भवति। अर्थात् यः पूर्वम् अन्नसाधनम् आसीत् शूर्पः, सः अधुना होमसाधनम् इति चेत् किञ्चित् युक्ततरं भवति। क्रियते इति लट् निर्देशः वर्तते। अतः वर्तमानकाले तु तस्य होमसाधनत्वं न सिद्धम् इत्यपि एका युक्तिः वर्तते। भवतु ततो हेतुः व्यर्थः। तर्हि किमर्थम् इदं वाक्यम् इति चेत् स्तुत्यर्थं। स्तुतिः प्ररोचनाय उपयुक्ता भवति। तस्मात् स्तुतित्वेनैव अन्वयः। तेन किम् अन्ते साधितम् इत्युक्ते अस्मिन् पादे प्रथमाधिकरणे युक्तम् अर्थवादानां स्थावकत्वेन प्रामाण्यमिति तत् तथैव रक्षितम्। अधुना श्लोकान् अहं पठामि। तेन ह्यन्नमिति प्रोक्तः वादः अर्थवादः हेतुः उत स्तुतिः। हेतुवादः वा उत स्तुतिर्वा इति संशयः। पूर्वपक्षी कथयति हिना हि इति शब्देन इत्यर्थः। श्रुता हेतुता हि शब्देन हेतुत्वं श्रुतं। तस्मात् शूर्पम् अन्यच्च अन्यच्च इत्युक्ते यद्यद् अन्नसाधनं तत्सर्वम् अन्यच्च होमसाधनं भवति विकल्पेन इति पूर्वपक्षः। तदानीं सिद्धान्ती कथयति शूर्पसाधनता श्रौती न अश्रौतैः सा विकल्प्यते। अश्रौतैः इत्युक्ते श्रुतिप्रमाण अनवगतैः प्रमाणान्तरेण अवगतैः दुर्बलप्रमाणेन अवगतैः सह श्रौती श्रुतिना विहिता न विकल्प्यते। शूर्पसाधनता श्रौती सा श्रौती साधनता न अश्रौतैः विकल्प्यते। अतः हेतुः निरर्थकः। स्तुतिः स्तुतिपरः एव अयं वादः। तस्मात् प्रवर्तिका प्ररोचिका इत्युक्ते कर्मणि प्रवर्तयति इत्यर्थः। अस्मिन् पादे अन्तिमम् अधिकरणं चतुर्थम् अधिकरणं मन्त्राधिकरणम् इति। अस्मिन्नपि अधिकरणे श्लोकद्वयम् अस्ति। पश्यन्तु, प्रथमपादे सर्वांशेन विधेः प्रामाण्यं निरूपितम्। तदनन्तरं वेदभागस्यैव अर्थवादस्य प्रामाण्यं निरूपितम्। अधुना अन्यस्य भागस्य मन्त्ररूपस्य प्रामाण्यं निरूप्यते। तर्हि अत्र अवसरसङ्गतिः वर्तते। निरूपणीयं यद्यत् तत् निरूपितम्। अधुना
अदु मंत्रस्य प्रामाण्य निरूपणार्थम् अवकाशः प्राप्तः, अवसरः प्राप्तः। अतः अवसर संगत्या मंत्रस्य प्रामाण्यम् अस्मिन् अधिकरणे निरूप्यते। मंत्रा उरुप्रथस्वेति किमदृष्टकहेतवः यागेषूत पुरोडाश प्रथनादेश्च भासकाः ब्राह्मणेनापि तद्भानात् मन्त्राः पुण्यैकहेतवः न तद्भानस्य दृष्टत्वात् दृष्टं वरमदृष्टतः। किमुच्यते पश्यन्तु। उरुप्रथस्व इत्ययं कश्चित् मन्त्रः। उरुप्रथस्व ऋते यज्ञपतिः प्रसताम् इति भवति। पुरोडाश प्रथनार्थः अयं मन्त्रः। तस्य अयमर्थः, मन्त्रस्य अयमर्थः। कः अर्थः? भो पुरोडाश त्वं उरु अर्थात् विपुलतया यथा भवति तथा प्रसर, समग्र स्थाने प्रसर इत्यर्थः भवतु। एवमादयः मन्त्राः याग प्रयोगेषु उच्चार्यमाणाः अदृष्टमेव जनयन्ति। सिद्धान्ते किं वक्ष्यते इत्युक्ते एतान् मन्त्रान् उक्त्वा कर्तव्य पदार्थः स्मर्तव्यः इति अग्रे निरूपयिष्यते। परन्तु पूर्वपक्षी किं कथयति तत्सर्वं किमपि नास्ति। मंत्रोच्चारणं केवलम् अदृष्टार्थं भवति, दृष्टप्रयोजनं नास्ति इति सः कथयिष्यति। एवमादयः मन्त्राः यागप्रयोगेषु उच्चार्यमाणाः अदृष्टमेव जनयन्ति, न तु अर्थप्रकाशनाय तदुच्चारणम्। पुरोडाश प्रथन लक्षणस्य अर्थस्य पुरोडाश प्रथन रूपः यः अर्थः तादृशस्य अर्थस्य अन्येनापि अवगन्तुं शक्यते। अन्येन इत्युक्ते केन? ब्राह्मणवाक्येनापि भासमानत्वात्। तर्हि मन्त्रेणैव तादृशः अर्थः स्मर्तव्यः इति कः नियमः अस्ति? अर्थस्मरणं तु ब्राह्मणवाक्येनापि सम्भवति, किम् उपायान्तरेणापि सम्भवति। मन्त्रेणैव स्मर्तव्यमिति को नियमः? अतः मन्त्रस्य उच्चारणं केवलम् अदृष्टार्थम् इति पूर्वपक्षी कथयति। उरुप्रथस्वेति पुरोडाशं प्रथयति इति हि ब्राह्मणवाक्यं। तर्हि अत्र ब्राह्मणवाक्येपि उरुप्रथस्व इति मन्त्रस्य कश्चन भागः वर्तते, तेन स्मरणं भवति। किञ्च प्रथयति इत्यपि तत्र धातुप्रयोगः वर्तते। प्रथयति इत्यस्यैव अर्थः सः विपुलप्रसारः। तर्हि ब्राह्मणवाक्येनापि तदवगमः भवति, अर्थावगमः इति चेत् एतावत्पर्यन्तं पूर्वपक्षः। सिद्धान्तेन उच्यते नैतद्युक्तम् इदं समीचीनं नास्ति, न उपपद्यते। किम्? अर्थप्रत्यायनस्य दृष्टप्रयोजनस्य सम्भवे सति केवल अदृष्टस्य कल्पयितुम् अशक्यत्वात् अस्माभिः कश्चन न्यायः पठितः, दृष्टे सम्भवति अदृष्टफलकल्पनायाः अन्याय्यत्वात् इति। तदेव मनसि निधाय वदति अर्थप्रत्यायनस्य दृष्टप्रयोजनस्य, अर्थप्रकाशनरूपस्य दृष्टप्रयोजनस्य सम्भवे सति केवल अदृष्टस्य कल्पयितुम् अशक्यत्वात्। तस्मात् दृष्टम् अर्थ अनुस्मरणमेव यागप्रयोगे मंत्रोच्चारणस्य प्रयोजनं भवति, न तु अदृष्टम्। तेन इदमपि पृष्टमासीत् ब्राह्मणवाक्येनापि स्मरणं भवति किल इति। तस्य उत्तरम् उच्यते ब्राह्मणवाक्येनापि अर्थ अनुस्मरण सम्भवे मन्त्रेणैव अनुस्मरणीयम् इति यः नियमः, अधुना नियमः अङ्गीक्रियते इति अवगम्यते। प्रकारान्तरेणापि अर्थस्मरणं सम्भवति, परन्तु प्रयोगकाले मन्त्रैः एव स्मरणं कर्तव्यम् इति नियमः क्रियते। तादृश नियमस्य अदृष्टं प्रयोजनं भवतु इति सिद्धान्ती कथयति। मन्त्रेणैव अनुस्मरणीयमिति यः नियमः आश्रितः तस्य दृष्ट असंभवात् अदृष्टं प्रयोजनमस्तु। मंत्रोच्चारणस्य अदृष्टं प्रयोजनं नास्ति। मंत्रोच्चारणस्य तु प्रयोग समवेत अर्थस्मरणमेव प्रयोजनं।
परन्तु मन्त्रेरैव स्मर्तव्यम् इति यः नियमः अङ्गीकृतः तस्य अदृष्टं प्रयोजनमस्तु इति सिद्धान्ती कथयति। अयं समग्रः विषयः श्लोकद्वयेन संगृहीतः वर्तते। मन्त्राः के मन्त्राः उरुप्रथस्व इत्यादयः मन्त्राः किम् अदृष्टैकहेतवः पुस्तके अदृष्टकहेतवः इति वर्तते, तत् सम्यक् नास्ति, अदृष्टैकहेतवः इति भवेत्। अदृष्टैकहेतवः इत्युक्ते अदृष्टमेव तेषां फलम् इति संशये काचन कोटिः। अन्या कोटिः का भवति? नास्ति दृष्टं प्रयोजनम् इति। यागेषु उत पुरोडाश प्रथनादेश्च भासकाः। अन्या कोटिः प्रदर्श्यते संशये किम् अदृष्टैकहेतवः यागेषु उत पुरोडाश प्रथनादेश्च भासकाः प्रयोग समवेत अर्थस्मारकाः। उत इत्यनेन वा इति शब्दस्य अर्थः उक्तः। तर्हि प्रथमश्लोकेन संशयः प्रदर्शितः। पूर्वपक्षः उच्यते ब्राह्मणेनापि तद्भानात् मन्त्राः पुण्यैकहेतव अदृष्टैकहेतवः इति पूर्वपक्षः। न पूर्वपक्षस्य निरासः। तद्भानस्य दृष्टत्वात् प्रयोगसमवेत अर्थस्मारकत्वेन तस्य दृष्टार्थकत्वं वर्तते मन्त्रस्य। कुतः तथा अङ्गीक्रियते? दृष्टं वरम् अदृष्टतः दृष्टे संभवति अदृष्टकल्पनायाः अन्यायत्वात् दृष्टमेव वरं श्रेष्ठम् इति समग्र अधिकरणस्य संग्रहः। अत्रैव प्राभाकरमतमुच्यते। अत्रैव मतान्तरेण पूर्वोत्तरपक्षौ आह। एतेषां प्राभाकराणां मते अत्रापि चोदनायाः प्रामाण्यं नास्ति इत्येव पूर्वपक्षः। तत् कथम् इति पश्यन्तु। मन्त्रब्राह्मणयोर्यद्वा कलहो विनियोजने न मन्त्रलिङ्ग सिद्धार्थम् अनुवक्ति इतरत् यः अनुवक्तितरद्यतः इति श्लोकः। अस्य मन्त्रस्य लिङ्गेन विनियोगे ब्राह्मणवाक्यम् अविवक्षितार्थं स्यात्। पश्यन्तु, उरुप्रथस्व ऋते यज्ञपतिः प्रथताम् इति मन्त्रः। मन्त्रार्थ अवलोकनेनैव अस्माभिः इदं ज्ञातुं शक्यते अयं मन्त्रः पुरोडाश प्रथनाङ्गम् इति अवगम्यते। लिङ्गेनैव, लिङ्गेन नाम अर्थगत सामर्थ्येन। तर्हि विनियोगार्थं किञ्चित् ब्राह्मणवाक्यं नापेक्षितम् इति स्थितिः वर्तते। परन्तु ब्राह्मणवाक्यमपि अस्ति। तर्हि अधुना उभयोर्मध्ये लिङ्गवाक्ययोर्मध्ये किं प्रमाणं विनियोजकं भवति इति कलहः अस्ति। तस्मात् चोदनायाः अप्रामाण्यम् इति कः कथयति? प्राभाकरमते पूर्वपक्षी कथयति। अस्य मन्त्रस्य लिङ्गेन विनियोगे सति ब्राह्मणवाक्यम् अविवक्षितार्थं स्यात्। यदि लिङ्गेनैव विनियोगः अङ्गीक्रियते तर्हि ब्राह्मणवाक्यं व्यर्थम्। यदि ब्राह्मणवाक्येन विनियोगः तर्हि लिङ्गं व्यर्थम्। वाक्येन विनियोगे मन्त्रलिङ्गं न विवक्ष्येत इति उभयोः विरोधात् अप्रामाण्यं चोदनायाः इति पूर्वपक्षः। सिद्धान्ती कथयति अत्र विरोधः एव नास्ति उभयोः। प्रबलं प्रमाणम् आदौ प्रवर्तते, तदनन्तरं कश्चन अर्थः सिद्धः भवति। इत्युक्ते लिङ्गम् अत्र प्रबलं प्रमाणं वर्तते, तेन आदौ विनियोगः क्रियते। कृतं चेत् क्लुप्तस्य अर्थस्य केवलम् अनुवादः वाक्यप्रमाणेन ब्राह्मणवाक्येन भवति इत्यवगम्यते। अधुना विरोधः एव नास्ति। विरोधः कदा भवेत्? लिङ्गेन क्वचित् विनियोगः, ब्राह्मणवाक्येन अन्यत्र विनियोगः, उभयोः अपि विनियोजकत्व अङ्गीकारे कलहः भवति। अत्र तु तथा नास्ति। लिङ्गम् एकमेव प्रमाणं विनियोजकं। विनियोजनानन्तरं क्लुप्तः यः अर्थः तम् अनुवदति वाक्यप्रमाणम्। अधुना विरोधः एव नास्ति इति सिद्धान्ती कथयति।
नायं विरोधः प्रबलेन हि लिंगेन विनियोग सिद्धौ वाक्यस्य अनुवादकत्वात् इति सिद्धान्तः। अयं समग्रः विषयः श्लोकेन उच्यते। मंत्रब्राह्मणयोर्यद्वा कलहो विनियोजने, विनियोजने कलहः इत्युक्ते विरोधः वर्तते। कयोः? मंत्रब्राह्मणयोः। अतः अप्रामाण्यमिति अस्माभिः अध्याहार्यम्। सिद्धान्तः उच्यते न कलहो नास्ति। मंत्रलिंग सिद्धार्थं मंत्रलिंगेन यः सिद्धः अर्थः तम् अनुवक्ति। कः? इतरत् प्रमाणम्। किं प्रमाणं? ब्राह्मणवाक्यम् इतरत् प्रमाणं मंत्रलिंग सिद्धम् अर्थमेव अनुवदति, न किंचित् विनियुज्यते अनेन। यस्मात् एवं विनियोगो नास्ति, अनुवादः एव अस्ति इत्युक्ते उच्यते, तस्मात् कलहो नास्ति इति अधिकरणविषयः संगृहीतः वर्तते। अधुना अत्र द्वितीयः पादः समाप्तिं येति अत्र समापयामः। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।